मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तनपुंसकलिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे षष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्ठे पाठे तत्र सर्वादौ वयं असृज् इति शब्दमादाय विमर्शं कृतवन्तः। तत्र नाम असृज् इत्यत्र कुत्वापवादभूतं षत्वमेव प्रवर्तते इति तत्र यद्वा इति पङ्क्तेः आरम्भं कुर्वता ग्रन्थकारेण यदुक्तं यद्वा व्रश्च आदिसूत्रेण व्रश्च इत्यादिसूत्रे सृजि अज्योः पदान्ते षत्वं कुत्वापवादः इति तत्र उक्तम्। अस्य च अभिप्रायः अस्माभिः विस्तरेण व्याख्यायां पठितः। तत्र तदेव यद्यपि सृष्टम् इत्यादौ अपदान्ते षत्वं सावकाशं भवति तथापि यजिसृज्योः पूर्वोत्तरसाहचर्येण पदान्तेऽपि विशिष्य विहितत्वात् निरवकाशत्वात् च पदान्ते षत्वं कुत्वापवादः भवति इति। तथा च विश्वसृडादौ देवेडादौ च षत्वं निर्बाधम्। अतएव सृजिदृशोः इति सूत्रे रज्जुसुट्भ्यां काम्यज्विधिसूत्रे उपीट्काम्यत् इति भाष्यप्रयोगः सङ्गच्छते इति भावः इति एतावान् आशयः अस्याः पङ्क्तेः भवति इति उक्तम्। ततः स्रज् ऋत्विज इत्यत्रापि तर्हि षत्वं कुतो न स्यात् इति चेत् तत्र उक्तं स्रग् ऋत्विक् शब्दयोस्तु निपातनादेव कुत्वं सिद्धं भवति इति। असृक् शब्दस्तु तर्हि नाम तथा चेत् असृज् शब्दे अपि तर्हि तत्र कुत्वं भवेत् इति चेत् तत्र उक्तं तथा न असृज् शब्देपि षत्वं तर्हि भवेत् इति चेत् तत्र उक्तं असृज् शब्दस्तु अस्य तेः औणादिके ऋज् प्रत्यये बोध्यः इति तत्र उक्तम्। एवं खलु। ततः तत्र कुत्वादिकं विधाय असृग् इति रूपद्वयं लभ्यते विकल्पचर्त्वञ्च वावसाने इति इत्यनेन। ततः असृञ्जी इति रूपद्वयं असृजि इति द्विवचने असृञ्जी इति बहुवचने रूपद्वयं साधितं। शसादौ तावत् विकल्पेन रूपद्वयं साधितं नाम तत्र असन्नादेशविकल्पेन पद्दन्नो वा सर्णशसन् इत्यादि सूत्रद्वारा तत्र असानि असृजा अस्ना असृग्भ्याम् असभ्याम् इत्यादीनि सर्वाणि अपि रूपाणि सर्वासु विभक्तिषु सर्वेषु वचनेषु अस्माभिः साधितानि। ततः जकारान्तेषु अग्रिमः ऊर्ज् इति शब्दः अस्माभिः पठितः। तत्र ऊर्क् ऊर्जी ऊर्ञ्जी इत्यादीनि उदाहरणानि दृष्टानि। तत्र नरजानां संयोगः भवति ऊर्ञ्जी इति बहुवचने इति तत्र पठितं। तत्र बहुर्जि प्रतिषेधो वक्तव्यः अन्त्यात् पूर्वं नुमम् एके इच्छन्ति इति तत्र वार्तिकम् अर्थतः मूले पठितं। नाम बहुर्जिनुं प्रतिषेधः अन्त्यात् पूर्वो वा नुम् अतः बहुर्ञ्जि वा कुलानि इति तत्र उदाहरणं दृष्टं। किञ्च ऊर्ञ्जि इत्यत्र नरजानां संयोगः यः कथितः दीक्षितेन
सोऽयं विषयः अथवा तादृशः अयं संयोगः भाष्यविरुद्धत्वात् उपेक्ष्यः इति व्याख्यात्रा तत्र प्रतिपादितम् अस्माभिः पठितञ्च। एवञ्च जकारान्ताः एते शब्दाः पठिताः। तदनन्तरं तत्र दकारान्तानां शब्दानां पठनम् आरब्धम् अस्माभिः। तत्र सर्वादिगणे पठिताः ये दकारान्ताः शब्दाः त्यद् तद् यद् एतद् इत्यादीनां शब्दानां रूपाणि तत्र साधितानि। तत्र त्यद् त्यत त्यद् त्येत्यानि, तत तद् तेतानि, यत यद् ये यानि, एतत् एतद् एते एतानि, इमानि रूपाणि सर्वासु विभक्तिषु सर्वेषु वचनेषु च अस्माभिः साधितानि। ततः अन्वादेशे तु एनद् भवति, सु अपि च अम् इत्यनयोः स्थाने, अतः तत्र एनत् इत्यादीनि रूपाणि अपि साधितानि। तत्र च द्वितीयाटौ स्वेनः इति अपि तत्र नाम द्वितीयायां तायाम् ओसि च इत्यत्र तु एन इति आदेशः एव भवति। अतः एनत् एने एनानि एनेन एनयोः इत्यादीनि रूपाणि अत्र भवन्ति इति अस्माभिः दृष्टम्। ततः तत्र विशिष्टः कश्चन दकारान्तः शब्दः अस्माभिः तत्र दृष्टः। तत्र बेभिद् इति शब्दः, तस्य कश्चन रूपसिद्धेः क्रमः अस्माभिः ज्ञातः। अयं शब्दः तत्र यङ्लुङन्तः नैव यङन्तः भवति। तत्र धातोरेकाचो हलादेः क्रियासमविहारे यङ् इति बेभिद्य इत्यस्मात् कर्तरि क्विपि सति बेभिद्य बेभिद् इति रूपं सिद्धं भवति। तच्च अस्माभिः गतपाठस्य अन्ते दृष्टं। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः च इत्थम् आसन्। यत्र बेभिद्यशब्दविषये उक्तं तद् एकवारं पठ्यन्ते। बेभिद्य इति यङन्ताद् धातोः इत्यर्थः। भितिर्विदारणे अस्मात् ञङि संज्ञोः इति द्वित्वे हलादिशेषे अभ्यासे चर्चा इति अभ्यासभकारस्य जष्ट्वेन बकारे गुणो यङ्लुकोः इति गुणे बेभिद्य इति रूपम्। तस्मात् सनाद्यन्ताधातवः इति धातुत्वात् क्विप् अतो लोपः यस्य हलः इति यलोपः बेभिद् शब्दात् स्वमोर्नपुंसकात् जष्टुचर्त्वे बेभिद् बेभिद् इति रूपम् इति भावः। एतद्रूपद्वयं भवति प्रथमपुरुषस्य एकवचने इति तत्र अस्माभिः पठितम्। ततः तत्र अयम् अस्माकं क्रमे हलन्तनपुंसकलिङ्गप्रकरणस्य षष्ठः पाठः गतपाठः प्रवृत्तः। अधुना प्रकरणस्यास्य हलन्तनपुंसकलिङ्गप्रकरणस्यास्य सप्तमः पाठः अस्माकं क्रमे तत्र अग्रे भवति आरब्धः। अस्मिन् सप्तमे पाठे तदेव बेभिद् इति शब्दमादाय एव अस्माभिः वर्तते विमर्शः कर्तव्यः। तर्हि अग्रे किमुच्यते इति पश्यामः। कथ्यते बेभिदीति व्याख्याता इंगितं करोति। मूले बेभिदी इति रूपं दत्तं कथयति अंश्यां रूपम् इति। नाम तत्र बेभिद् औ इत्यस्य स्थाने नपुंसकाच्च इत्यनेन शी इति आदेशः बेभिद् ई मेलनेन बेभिदी इति रूपं तत्र सिद्धं भवति द्विवचने। सम्यक्। ततः प्रकृते बहुवचनस्य रूपम् अस्माभिः साधनीयं वर्तते। बेभिदि ब्राह्मणकुलानि इति
रूपं साधनीयं वर्तते। तत्र केचन विचाराः उच्यमानाः वर्तन्ते। आदौ मूलं पश्यामः। मूले उच्यते मूलं प्रति इंगितं करिष्यते व्याख्यात्रा, परन्तु ततः पूर्वं व्याख्यात्रा किमुच्यमानं वर्तते, जश्शसोः शौ, नाम जश्शसोः शिः इत्यनेन जसः स्थाने शी भवति, शसः स्थाने अपि शी भवति। शौ झलन्तलक्षणनुमम् आशङ्क्य आह, एवं खलु। बेभिद् इत्यत्र यः दकारः वर्तते सः दकारः झल् प्रत्याहारे अन्तर्भवति खलु, जब गडदर्श। अतः झलन्तत्वात् प्रकृते नुम् स्यात्। बे भी न द इ अनुस्वारः पुनः परसवर्णत्वेन अनुस्वारस्य नकारः एव लभ्येत। तस्मात् बे भिन्दि इति रूपं स्यात्, परन्तु तन्नापेक्षितं। रूपमत्र किमपेक्षितं? बे भिदि ब्राह्मणकुलानि इत्येव। नाम ब्राह्मणकुलानि तत्र नपुंसकलिङ्गस्फोरणाय विशेष्यपदं पठितं। बेभिदि इति एव प्रयोगः तत्र बहुवचने अपेक्षितः। सम्यक् कथयति, जश्शसोः शौ झलन्तलक्षणनुममाशङ्क्य आह। शौ इति मूले पश्यन्तु। शौ अल्लोपस्य स्थानिवत्वात् अझलन्तत्वान्नुम् इति। नाम शौ परतः तत्र अकारलोपः यः अस्माभिः कृतः खलु, केन कृतः? अतोलोपः इत्यनेन। सः स्थानिवद्भावं प्राप्नोति, केन? अचः परस्मिन् पूर्वविधौ इत्यनेन। तदेव उच्यते शौ स्थानिवद्भावत्वात्। नाम स्थानिवद्भावेन अकारेण व्यवधानं तत्र क्रियते। अकारेण व्यवधानं यदि क्रियते तर्हि झलन्तत्वं बेभिद् इत्यस्य न लभ्यते, तदा तु अकारान्तत्वं लब्धम्, एवं खलु। तथा चेत् झलन्तत्वाभावात् प्रकृते नुम् न स्यात्, नुम् न भवति इति उच्यते। सम्यक्। स्थानिवत्वादिति तद् व्याख्यात्रा यदिङ्गितं कृतं तदस्माभिः मूले पठितमेव। नाम तदेव शौ अल्लोपस्य स्थानिवत्वात् अझलन्तत्वात्, नाम झलन्तत्वं न लभ्यते, अतः नुम् न भवति। नाम झलन्तलक्षणः नुम् अत्र न भवति, केन? तदेव नपुंसकस्य झलजः इत्यनेन। कथयति तदेव स्थानिवद्भावः कथमिति अग्रे कथयन्नस्ति। अचः परस्मिन् इत्यनेन इति शेषः। नाम अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावः भवति। परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति च अर्थः अस्माभिः अचः परस्मिन् पूर्वविधौ इत्यस्य ज्ञायते एव। सम्यक्। अग्रे कथयति, न च अत्र अल्लोपस्थानीभूतात् अचः, एवं खलु। अल्लोपः, अल्लोपस्य स्थानीभूतः यः वर्तते अच्, अचः पूर्वः दकारः एव, न तु इकारः। नाम तस्मात् पूर्वं दकारः एव वर्तते, इकारस्तु नास्ति। तस्य दकारेण व्यवधानात्, नाम मध्ये दकारेण व्यवधानं कृतं वर्तते। तथा च नुम् विधिः स्थानीभूतात् अचः पूर्वस्य विधिर्न इति वाच्यम्। नाम एवं चेत् प्रकृते नुम् विधिः यः वर्तते सः नुम् विधिः स्थानीभूतात् अचः पूर्वस्य नास्ति इति। यतोहि ततः पूर्वं दकारः अस्ति, दकारस्य तु यः कोऽपि विधिः न कर्तव्यः वर्तते। ततः पूर्वं यः इकारः तस्य खलु नुम् विधौ कर्तव्ये इति खलु वक्तव्यम्, एवं खलु। कथयति, अचः परस्मिन् इति व्यवहितपूर्वस्यापि ग्रहणस्य उक्तत्वात् इति। नाम
अचः परस्मिन् पूर्वविधौ इत्यत्र पूर्वत्वेन यः विधिः दृश्यमानः वर्तते तस्य व्यवहितपूर्वस्यापि ग्रहणं भवति। नाम दकारेण व्यवधानं तत्र अस्ति चेदपि ग्रहणं भवति इति पूर्वम् उक्तं वर्तते। तदेव नाम अचः परस्मिन् पूर्वविधौ इत्यत्र एतेन स्थानिवद्भावो न भवति, यतोहि पूर्वत्वेन दृष्टस्य विधिः नास्ति। यत्र पूर्वत्वेन दृष्टः कः? स्थानिभूतात् अचः पूर्वत्वेन दृष्टः, तत्र दकारः वर्तते। नुम् तु कस्य भवति? मिदचोन्त्यात् इति परिभाषाबलात् अन्त्यः यः अच् वर्तते तस्य खलु नुम् भवति, अतः तत्र खलु कश्चन विधिः जायमानः वर्तते इति चेत् तत्र अचः परस्मिन् पूर्वविधौ इत्यत्र पूर्वत्वेन दृष्टस्य विधौ कर्तव्यं, नाम पूर्वत्वं तत्र व्यवहितमपि अङ्गीक्रियते इति भावः। इति भाष्यादिषु सिद्धान्तितं वर्तते अथवा सिद्धान्तितं स्यात्। अस्तु, अग्रे उच्यते क्वौ लुप्तं न स्थानिवत्। क्वपि लुप्ते स्थानिवद्भावो न भवति। कथयति? इति तु न सार्वत्रिकं, नाम इति सर्वत्र न प्रवर्तते। प्रकृते क्विपः सर्वलोपः खलु कृतः अस्माभिः। कुतः न सार्वत्रिकं? नाम सर्वत्र न प्रवर्तते, क्वचित् प्रवर्तते क्वचित् न प्रवर्तते। अयं निषेधः। कथमिदमुच्यते इति चेत् दीधिः वेविटाम् इत्यत्र कैयटे स्पष्टं। नाम दीधिः वेविटाम् इति सूत्रे कैयटाचार्येण विविधैः प्रमाणैः क्वौ लुप्तं न स्थानिवत् इति सार्वत्रिकं न भवति इति तत्र प्रतिपादितं वर्तते इति भावः। सम्यक्। एवं तर्हि झलन्तत्वं न भवति, नाम स्थानिवद्भावेन अकारः तत्र लभ्यते, झलन्तत्वं न भवति। झलन्तत्वाभावात् नपुंसकस्य झलचः इत्यनेन सूत्रेण झलन्तलक्षणः नुम् अत्र न प्रवर्तते इति झलन्तलक्षणनुमः तु निवृत्तिः जाता। परन्तु इदानीमग्रे अजन्तलक्षणनुमः नुम् तु अत्र भवितुमर्हत्येव खलु। अतः तदर्थं पूर्वपक्षः उपस्थाप्यते। पश्यन्तु, ननु अल्लोपस्य स्थानिवत्वात्, एवं खलु, स्थानिवद्भावं प्राप्नुयात् नाम अल्लोपः, अर्थात् अकारधर्मं प्राप्नुयात् नाम अल्लोपः। कथयति? झलन्तलक्षणनुमः अभावे अपि, झलन्तलक्षणः नुम् तत्र प्रवृत्तः न स्यात् चेदपि अजन्तलक्षणो नुम् दुर्वारः, नाम नपुंसकस्य झलचः इत्यनेन झलमाश्रित्य एव नुम् विधीयते इति तु नास्ति। अचमाश्रित्य अपि नुम् विधीयते खलु। झलचः इति तत्र उच्यते। झल अचः, झलः अचश्च नुम् भवति इत्युच्यते। तदेव कथयति अजन्तलक्षणो नुम् दुर्वारः, नाम अजन्तलक्षणः नुम् वारयितुं न शक्यते, निवारयितुं न शक्यते। परन्तु शक्यते, तस्य उपायः उच्यते। कथयति? इत्यतः आह, किमाह? अजन्तलक्षणस्तु नुम् नेति। मूले उक्तं खलु अजन्तलक्षणस्तु नुम् न इत्युच्यते। कुतः न तदुच्यते। कुतित्यतः आह? स्वरविधौ स्थानिवत्वाभावादिति। मूले पश्यन्तु, स्वविधौ इति अस्ति। तत्र स्वस्य एव नुम् विधिः इत्युच्यते। नाम स्वविधौ स्थानिवत्वाभावात् तत्र नपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वार इति उच्यते खलु। तत्र तु स्वर अस्ति, परन्तु तत्र स्वविधिः अस्ति। अस्तु, पश्यामः किं कथयति। स्वविधौ स्थानिवत्वाभावात् इति उच्यते। नाम तदेव कथयति अल्लोपस्य स्थानिवत्वमाश्रित्य मित्वात् अन्त्यात् अचः परः प्रवर्तमानः हि नुम्। एवं खलु, मित्वात् अचः परः प्रवर्तमानः यः नुम्
दकारोपरितनस्य अकारोपलक्षितदेशस्य उपरि प्रवृत्तिमर्हति। एवं खलु। नाम इदानीं स्थानिवद्भावेन अकारः लब्धः, अजन्तत्वमस्ति अधुना। तर्हि इदानीं बेभिद इत्यत्र भकारोत्तरवर्ती यः इकारः वर्तते तस्य नुं न भविष्यति। यतोहि स्थानिवद्भावेन अकारः नाम लोपादेशः अवत् जातः यदि, तर्हि बेभिद् नाम तर्हि अजन्तत्वमस्ति अस्य शब्दस्य। अधुना अजन्तत्वमस्ति नाम अकारान्तत्वमस्ति। अकारान्तत्वमस्ति तर्हि मिदुचोन्त्यात् परः इति परिभाषाबलात् अ इति यः अन्ते वर्तते तस्य अकारस्य खलु नुमा भाव्यम्। एवं खलु। यद्यपि सः तत्र न दृश्यते, स्थानिवद्भावेन तत्र आरोपितः वर्तते, तथापि तस्य नुं भविष्यति। तर्हि दकारात् परतः आगत्य अयं नुं स्थास्यति। नाम दकारात् परतः यः अ अस्ति, यः न दृश्यते, स्थानिवद्भावेन आगतः वर्तते, तस्य अयं नुं भविष्यति। तदेव कथयति। पुनः पश्यामः, पुनः पठामः पङ्क्तिम्। अल्लोपस्य स्थानिवत्वम् आश्रित्य मित्वात् अन्त्यात् अचः परः प्रवर्तमानो हि नुं दकारोपरितनस्य अकारोपरिलक्षितदेशस्य उपरि। नाम तद् स्थानिवद्भावेन यः अकारः नाम दकारात् परतः स्थानिवद्भावेन यः अकारः लब्धः वर्तते, तादृश अकारोपलक्षितदेशस्य उपरि नाम ततः अग्रे प्रवृत्तिम् अर्हति। एवं खलु। कथयति। तथा च लोपस्थानीभूतस्य स्वस्य एव अत्र नुं विधिः। एवं खलु। नाम लोपस्य स्थानीभूतः यः अकारः वर्तते तस्य स्वस्य स्थाने एव अत्र नुं विधिः भवति खलु, वा न वा इति चेत् तदेव कथयति अग्रे। तस्मिन् कर्तव्ये अल्लोपस्य स्थानिवत्वं न सम्भवति। एवं खलु। कुतः? स्थान्यपेक्षया पूर्वस्य एव विधौ अचः परस्मिन् इति प्रवृत्तेः एवं तत्र युक्तिः अस्ति। एवं खलु। नाम स्थानीभूतः कः अस्ति? अ। तस्मात् पूर्वः कः अस्ति? द इति। पूर्वस्य एव विधौ अचः परस्मिन् इत्यस्य प्रवृत्तेः नाम पूर्वस्य विधिः तत्र कश्चन क्रियमाणः स्यात्। प्रकृते तु दकारस्य यः कोऽपि विधिः न क्रियमाणः अस्ति। एवं खलु। तदेव कथयति अग्रे। स्थानिवत्सूत्रमपि स्थानीभूतस्य स्वस्य कार्यविधौ न प्रवर्तते। नाम इतः प्राक्तनपङ्क्तिः अवगता खलु। नाम तत्र परनिमित्तः अजादेशः स्थानिवत् स्यात् पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। इदानीम् अत्र अल्लोपः यः वर्तते सः स्थानिवद् भवति, तस्य नुं विधिः अत्र कर्तुं न शक्यते। कुतः? यतोहि अत्र स्थानिवद्भावं कर्तुं तस्मात् पूर्वत्वेन नाम पूर्वत्वेन कश्चन विधिः दृश्यमानः स्यात्। अधुना यः नुं वर्तते सः नुम् अव्यवहितस्यापि इकारस्य नास्ति। बेभिद् इत्यत्र विद्यमानः बकारोत्तरवर्ती यः इकारः, परन्तु इदानीं तु अस्य अ इत्यस्य एव नुमः प्रसङ्गः उपस्थितः वर्तते। ततः च पूर्वत्वेन दृष्टः यः कोऽपि विधिः नास्ति इति कृत्वा प्रकृते स्थानिवद्भावः एव न भवति। अचः परस्मिन् पूर्वविधौ इत्यस्य प्रवृत्तिरेव न भवति। तर्हि स्थानिवद्भावेन अकारः एव न यदि लब्धः तर्हि तस्य नुमागमोऽपि कुतः इति अत्र उच्यमानं वर्तते। किञ्च नाम अस्तु एतेन स्थानिवद्भावः न भवतु, स्थानिवत्सूत्रेण भावः भवतु, तदुच्यते। कथयति। स्थानिवत्सूत्रमपि नाम स्थानिवदादेशो नल्विधौ अचः परस्मिन् पूर्वविधौ इति सूत्रं तु वारितं, परन्तु तत्र स्थानिवदादेशो नल्विधौ तत्सूत्रमपि स्थानीभूतस्य स्वस्य कार्यविधौ नाम स्थानीभूतः यः स्वयमेव वर्तते तत्र कश्चन, यथा प्रकृते अकारः लब्धः वर्तते, स्वस्य कार्यविधौ न प्रवर्तते। कुतः न प्रवर्तते? अनल्विधौ इति निषेधात्। नाम आदेशः स्थानिवत् स्यात्, परन्तु न तु स्थान्यराश्रयविधौ नाम स्थानीभूतम् अलमाश्रित्य तत्र कश्चन विधिः यदि क्रियमाणः भवति तदा तत्र स्थानिवद्भावः न भवति। अतः तस्यापि अत्र प्रवृत्तिः नास्ति। सम्यक्।
अतः अजन्तलक्षणः नुमपि अत्र न प्रवर्तते इति भावः। अग्रे कथयति अचः परस्मिन् इति सूत्रे पूर्वविधौ इत्यपनीय एवं खलु अपरविधौ इति वक्तव्यं स्वविधौ स्थानिवत्वार्थम् एवं खलु इति वार्तिकं तु भाष्ये प्रत्याख्यातम् इत्यदोषः। नाम स्वविधौ अपि स्थानिवद्भावः उक्तः वर्तते वार्तिककृता भाष्ये, तत्तु भाष्यकृता भाष्यकारेण प्रत्याख्यातं वर्तते। अतः स्वविधौ स्थानिवद्भावः न भवति इत्येव भाष्यस्य स्वारस्यं वर्तते। अतः प्रकृते स्थानिवत्वेन यः आश्रितः भवति अकारः तस्य वस्तुतः स्थानिवद्भाव एव तत्र न भवति। अतः तत्र नुमपि न शङ्क्यः इति भावः। अतः अजन्तलक्षणनुमपि अत्र न भवति इति आशयः वर्तते स्वविधौ स्थानिवत्वाभावात् इत्यस्याः पङ्क्तेः। अतः अत्र सर्वात्मा नुं न भवत्येव। अतः बहुवचने किं रूपं बेभिदि इत्येव रूपम् अत्र बहुवचने भवति। सम्यक्। ब्राह्मणकुलानि तर्हि प्रथमा कथं बेभित् बेभिद् बेभिदी बेभिदि सम्बोधने किं हे बेभित् हे बेभिद् हे बेभिधि हे बेभिदी हे बेभिदि ब्राह्मणकुलानि ब्राह्मणकुलानि इति सर्वत्र वक्तुं शक्यते। द्वितीया समाना एव अस्ति बेभित् बेभिद् बेभिदी बेभिदि। तृतीया बेभिदा बेभिद्भ्याम् एवं खलु बेभिद्भिः। चतुर्थी बेभिदे बेभिद्भ्यां बेभिद्भ्यः। पञ्चमी बेभिदः बेभिद्भ्यां बेभिद्भ्यः। षष्ठी बेभिदः द्विवचने बेभिदोः बेभिदां। सप्तमी बेभिदि बेभिदोः बेभित्सु इत्यादीनि रूपाणि अत्र अवगन्तव्यानि। सम्यक्। अग्रे कौमुद्याम् उक्तं चेच्छिदि। अत्रापि साक्षात् तथैव रूपाणि यथा अस्माभिः बेभिद् इत्यस्य शब्दस्य अत्र चेच्छिद् इति शब्दः भवति। प्रकृते छिदिर्द्वैधीकरणे इति धातुः भवति। तस्मात् यङ् नाम पूर्वदेव सर्वापि प्रक्रिया धातोः द्वित्वं छिद् छिद् य एवं खलु तदेव अभ्यासकार्यं हलादिशेषः छि छिद् य एवं किल गुणः। ततः अपि पूर्वम् अभ्यासे चर्चा इत्यनेन चकारस्य स्थाने छकारस्य स्थाने चकारः आगच्छति। चिच्छिद् य अभ्यासस्य गुणो यं लुकोः इत्यनेन गुणः भवति। चेच्छिद् य तत्र तुगागमः अपि मध्ये भवति दीर्घात् इत्यनेन सूत्रेण तस्य चश्चुत्वेन चकारः लभ्यते। चेच्छिद्य इति भवति। तदनन्तरम् अतोलोपः इत्यनेन अकारलोपः यस्य हलः इत्यनेन यकारलोपोऽपि चेच्छिद् इति शब्दः सिद्धः भवति। तर्हि अस्यापि यथा अस्माभिः बेभित् इत्यस्य रूपाणि साधितानि तद्वदेव रूपाणि प्रथमाविभक्तेः एकवचने चेच्छित् चेच्छिद् द्विवचने चेच्छिदी बहुवचने चेच्छिदि एवं रीत्या रूपाणि। संबोधने हे चेच्छित् हे चेच्छिद् हे चेच्छिदी हे चेच्छिदी ब्राह्मणकुलानि अथवा क्षत्रियकुलानि। ततः द्वितीयायां समानमेव चेच्छित् चेच्छिद् चेच्छिदी चेच्छिदि। सम्यक्। तृतीया चेच्छिदा चेच्छिद्भ्यां चेच्छिद्भिः। चतुर्थी चेच्छिदे चेच्छिद्भ्यां चेच्छिद्भ्यः।
पंचमी चेच्छिदः चेच्छिद्भ्यां चेच्छिद्भ्यः। षष्ठी चेच्छिदः चेच्छिदोः चेच्छिदां। सप्तमी चेच्छिदि चेच्छिदोः चेच्छित्सु। एवं रीत्या अत्र रूपाणि इमानि अवगन्तव्यानि। सम्यक्। अग्रे कथयति तत्र इति दान्ताः। मूले व्याख्याता अपि कथयति इति दान्ताः नाम हलन्त नपुंसकलिङ्गप्रकरणे दकारान्ताः शब्दाः अत्र भवन्ति सम्पन्नाः इति। समीचीनम्। इदानीम् अग्रे व्याख्याता कथयति अथ चकारान्ताः निरूप्यन्ते इति। तत्र चकारान्तानां शब्दानां निरूपणम् अधुना भवति। नाम हलन्तनपुंसकलिङ्गे चकारान्ताः ये सन्ति तेषु सर्वादौ प्रकृते गवाञ्च इति शब्दः अथवा गवाच् इति शब्दः आरभ्यते। अस्य शब्दस्य विषये कानिचन पद्यानि नाम तत्र प्रसिद्धानि वर्तन्ते। यद्यपि तत्र तानि पद्यानि अत्र उक्तानि वर्तन्ते तेषां नाम प्रश्नात्मकत्वेन कानिचन पद्यानि वर्तन्ते तानि अत्र पठ्यमानानि वर्तन्ते। इमानि च पद्यानि तदेव नाम येषु पद्येषु प्रश्नः कृतः वर्तते। सः प्रश्नः कः अपि च कः अर्थः एतेषां पद्यानाम् एतत् पद्यस्य ततश्च कोऽर्थः एतत् पद्यद्वयस्य यदग्रे पठ्यमानं वर्तते। आदौ पद्यं सामान्यतया पठामः तदनन्तरम् एतत् पद्यद्वयस्य अर्थमपि पश्यामः। तत्र कथयति जायन्ते नैव आदौ नाम प्रश्नत्वेन यानि पद्यानि सन्ति तानि व्याख्यातरा पठ्यमानानि वर्तन्ते। तेषु तत्पद्यद्वये यः प्रश्नः कृतः वर्तते तस्य प्रश्नस्य उत्तरं मूले उक्तं वर्तते। सम्यक्। सम्बन्धः केन शब्देन सह गवाञ्च इति यः चकारान्तः शब्दः अग्रे पठनीयः वर्तते तेन सम्बन्धः वर्तते। अतः प्रकृते व्याख्यात्रा प्रश्नत्वेन पद्यद्वयं स्थाप्यमानं वर्तते। तत्र उत्तरं तस्य दास्यति मूले। अतः आदौ प्रश्नान् अवगच्छामः। प्रश्नः कः वर्तते गवाञ्च इति शब्दविषये कः प्रश्नः क्रियमाणः वर्तते तत्र उच्यते। आदौ व्याख्यायां पद्यं पठामः। जायन्ते नवसौ तथामि च नव भ्यां भिस्भ्यां संगमे षट् संख्यानि नवैव सुप्यथ जसि त्रीण्येव तद्वच्छसि चर्त्वान्यवचस्सु कस्य विबुधाः शब्दस्य रूपाणि तज्जानन्तु प्रतिभास्ति चेत् निगदितुं षाण्मासिकोऽत्राविधिः इति। अर्थात् तदेव व्याख्याता कथयन्नस्ति इति प्राचीनस्य कस्यचित् प्रश्नस्य श्लोकद्वयेन उत्तरम् आह। नाम प्राचीन एतद् उक्तं तस्य श्लोकद्वयस्य अत्र उत्तरं कथयन्नस्ति। कोऽर्थः नाम जायन्ते नवसौ नाम तत्र आदौ उच्यते
तत्र अन्वयः वर्तते, अन्ते पश्यन्तु। जानन्तु प्रतिभास्ति चेत् निगदितुं षाण्मासिकोऽत्रावधिः। एतदादौ पश्यन्तु। अस्तु, अस्य विषये अपि पश्चात्, अस्याः पङ्क्तेः अर्थमपि पश्चात् कथयिष्यामि। सामान्येन अर्थः वर्तते, भवतां कृते षण्णां मासानाम् अवधिः दीयते। यदि मम प्रश्नस्य उत्तरं भवन्तः जानन्ति तर्हि निगदितुं नाम वक्तुम्, अस्य अर्थं वक्तुं भवन्तः प्रभवन्ति। तदर्थं षण्मासानाम् अवधिः अथवा कालः भवतां कृते वर्तते। अस्तु, प्रश्नस्य अर्थः अवगन्तव्यः। जायन्ते नवसौ, तत्र तादृशशब्दं जानन्तं, तादृशं शब्दं ज्ञातुं भवन्तः यत्नं कुर्वन्तु। तत्र उक्तं जायन्ते नवसौ, नाम यत्र सुप्रत्यये परतः, सुप्रत्ययः यत्र परतः भवति तत्र नवरूपाणि भवन्ति। कति रूपाणि? नवरूपाणि, एवं खलु? तथामि च नव, अपि च अं प्रत्यये परतः अपि नवरूपाणि भवन्ति, एवं खलु? 18 जातानि किल? अग्रे कथयति भ्यां भिस् भ्यसान् सङ्गमे षट्संज्ञकानि, अपि च भ्यां भिस् भ्यस् इत्यत्र, नाम एतेषां सङ्गमे, नाम एते प्रत्ययाः यदा परतः भवन्ति तदा षट् संख्यानि, नाम षट् रूपाणि भवन्ति। तर्हि षट् भ्यामि, षट् भिसि, षट् भ्यसि, एवं खलु? नाम षट् 18 रूपाणि इमानि इतोपि भवन्ति। 37 जातानि खलु, नाम आहत्य सर्वाणि। कथयति नवैव सुपि जसि त्रीण्येव, नवैव सुपि अथ जसि त्रीण्येव, नवैव सुपि, सुप् प्रत्यये परतः अपि तत्र नवरूपाणि भवन्ति। सुप् सु ङि ओस् सुप् इति खलु उच्यते। अतः नवरूपाणि तत्र जातानि 45। कथयति जसि त्रीण्येव, जसि परतः तु त्रीणि रूपाणि भवन्ति 48। तद्वत् छसि, शसि अपि त्रीणि रूपाणि भवन्ति, एवं खलु? ततः कथयति चत्वारि, क्षन्तव्यं, चत्वारि अन्यवचस्सु, एवं खलु? अपि च अन्येषु वचनेषु चत्वारि रूपाणि भवन्ति। एतानि रूपाणि, एतानि स्थलानि विहाय कानि? सु, अं, भ्यां भिस् भ्यस्, सुप्, जस्, शस्, एतानि स्थलानि विहाय अन्यानि यानि स्थलानि अत्र लब्धानि, तत्र चत्वारि रूपाणि भवन्ति, एवं खलु? तर्हि पश्यन्तु, औ इति एकः अवशिष्टः, तदनन्तरं नाम प्रथमविवचने औ, प्रथमायाम् औ, द्वितीयायाम् औ, तृतीयायां टा, चतुर्थ्यां ङे, पञ्चम्यां ङस्, सप्तम्यां ङि ओस्, आमपि ङस् ओस् आम्, एतानि अवशिष्टानि वर्तन्ते। सम्यक्। तर्हि एतानि कानि? पुनः एकवारं गणनां कुर्मः। प्रथमायाम् औ, तस्य परिगणनं न जातम् अस्ति। द्वितीयायाम् औ, तस्यापि परिगणनं न जातं वर्तते। प्रत्ययद्वयं जातं खलु? नाम त्रिषु पद्यानां त्रिषु पङ्क्तिषु अथवा प्रथमपद्ये येषां गणना न जाता वर्तते तान् परिगणयामः। द्वितीयः औट् इति औट् इति इत्यनयोः परिगणनं कृतं, द्वौ जातौ, विभक्तिद्वयं जातं खलु?
अग्रे टा इत्यस्यापि परिगणनं न जातं वर्तते। सम्यक् टाभ्यां भिस् अनयोः तु परिगणनं जातं। सु औ जस् सु इत्यस्यापि परिगणनं जातं, जस् इत्यस्यापि जातं। सम्यक् अम् इत्यस्यापि परिगणनं जातं, शस् इत्यस्यापि परिगणनं जातं। टा इत्यस्य परिगणनं न जातं, तत् परिगणितम् अस्माभिः, नाम अवशिष्टेषु अस्माभिः परिगणितं। त्रयः जाताः एतावता। चतुर्थी एकवचने ङे इत्यस्य परिगणनं न जातं, भ्यां भ्यस् इत्यनयोः परिगणनं जातं। ततः ङस् इत्यस्यापि परिगणनं न जातं, भ्यां भ्यस् इत्यनयोः परिगणनं जातं, नाम पञ्चम्यां। षष्ठ्याम् अपि ङस् भवति, तस्य परिगणनं न जातं। ओस् इत्यस्य परिगणनं न जातम्, आम् इत्यस्य परिगणनं न जातं, ङि इत्यस्य परिगणनं न जातम्, ओस् इत्यस्य परिगणनं न जातं, सुप् इत्यस्य तु परिगणनं जातं। तर्हि आहत्य 10 वर्तन्ते। सम्यक्। तर्हि एषु 10 वचनेषु परतः तत्र चत्वारि चत्वारि रूपाणि भवन्ति। तर्हि 10 इत्यस्य गुणनं तदेव चत्वारि इत्यनेन सह कुर्मः यदि, चतुश्चत्वारिंशत् रूपाणि इतोपि अत्र लप्स्यन्ते। नैव, सत्यं सत्यं, चतुश्चत्वारिंशत्। तर्हि 95 इति चिन्तयामि अहम्। एवं खलु? अतः तत्र एकवारं मम गणना सम्यक् अस्ति वा इति द्रष्टव्यं। पश्यामः, अत्र यदि कोऽपि दोषः स्यात् अग्रे परिष्कर्तुं शक्यते, परन्तु सामान्यतया श्लोकस्य अर्थः तु अस्माभिः दृष्टः सम्यक्। तर्हि किमुक्तं? चत्वारि अन्यवचस्सु कस्य विबुधाः शब्दस्य रूपाणि, कस्य विबुधाः कस्य शब्दस्य रूपाणि, एवम् अन्वयः, कस्य शब्दस्य रूपाणि तज्जानन्तु। के विबुधाः भवन्तः, हे विबुधाः तज्जानन्तु। प्रतिभा अस्ति चेत्, यदि भवत्सु तत्र प्रतिभा वर्तते, निगदितुं षाण्मासिकोऽत्रावधिः। भवतां कृते अत्र एतत् कथनाय षाण्मासिकः अवधिः वर्तते इति भावः। सम्यक् इत्यस्ति विषयः। अतः प्रकृते तत्र अस्माभिः इदानीं द्रष्टव्यं वर्तते। अत्र गणनायै एकः क्रमः इतोपि आश्रयणीयः। श्लोकमादाय एकां तालिकां कर्तुं शक्नुमः। सु औजस् अम् औक्षस् एवं रीत्या क्रमेण तालिकां कर्तुं शक्नुमः। सुपरतः सुप्रत्यये परतः 9 रूपाणि इत्युक्तानि खलु। औ परतः तु 4, नाम तत्र उक्तं खलु किं, 4 अन्यवचस्सु। जसि परतः 3 भवन्ति, आहत्य कति जातानि? 16, एवं खलु। ततः अमि परतः 9, औटि परतः 4, शसि परतः 3, पुनः कति जातानि? 16। टा परतः 4, भ्यामि परतः 6, भिसि परतः अपि 6। यतो भ्यां भिस् भ्यसां सङ्गमे 6 संज्ञकानि, एवं खलु उक्तम्। आहत्य कति जातानि? 16। तर्हि एतावता सर्वाणि आहत्य कति जातानि इति चेत्, मया 3 16 16 इति गणना कृता किल। 16 मध्ये 16 इति सङ्ख्यां योजयामः, ततः पुनः 16 इति सङ्ख्यां योजयामः, 48 जातानि एतावत्। पुनः ङे परतः 4, भ्यामि परतः 6, भ्यसि परतः पुनः 6, इमानि अपि आहत्य 16 जातानि योजयामः। तत्र 64 जातानि। सम्यक्। इदानीं ङसि परतः 4, भ्यामि परतः 6, पुनः भ्यसि परतः 6, इमानि अपि 16 जातानि। कति जातानि आहत्य? 80। इदानीं ङस् परतः 4, ओसि परतः अपि 4, आमि परतः अपि 4, 12 जातानि। तर्हि आहत्य कति जातानि? 92।
ङी परतः चत्वारि, ओसि परतः चत्वारि, सुपि परतः तु कति उक्तानि? नवैव सुप्यथ इत्युक्तं खलु, अतः नव भवन्ति। अतः इमानि आहत्य सप्तम्यां 17 जातानि। तर्हि आहत्य 9,100 रूपाणि अत्र अस्माभिः अवगन्तुं शक्यानि। अस्तु, तर्हि तत्र प्रश्नः कृतः एव वर्तते, नाम चत्वारि अन्यवचस्सु कस्य शब्दस्य रूपाणि इति, नाम एतावन्ति 9,100 रूपाणि कस्य शब्दस्य भवन्ति इति विबुधाः भवन्तः जानन्तु। यदि प्रतिभा वर्तते एतद् वक्तुं भवतां सविधे षाण्मासात्मकः अत्र अवधिः अथवा कालः वर्तते इति भावः। सम्यक् इति केनचन रुचिकरः प्रश्नः तत्र उपस्थापितः वर्तते। व्याख्याता अग्रे कथयति, अस्य प्राचीनस्य कस्यचित् प्रश्नस्य श्लोकद्वयेन उत्तरमाह। नाम प्राचीनः तत्र प्राचीनेन कश्चन प्रश्नः अयं पृष्टः वर्तते, तस्य श्लोकद्वयेन, नाम श्लोकः अपि अयं प्राचीनः इति कथयति, तस्य अयं ग्रन्थकारः नाम भट्टोजिदीक्षितः श्लोकद्वयेन तत्र उत्तरं कथयति इति। व्याख्याता इङ्गितं करोति, गवाक्छब्दस्येति अर्चागतिभेदत इति। मूले आदौ श्लोकद्वयं पठामः एव, तदनन्तरं तस्य श्लोकद्वयस्य अग्रे अन्वयमुखेन अथवा व्याख्यात्रा यथा तत्र अर्थः उक्तः वर्तते, कृतस्य च प्रश्नस्य, नाम एवं रीत्या 9,100 रूपाणि अथवा तावन्ति रूपाणि कथं सम्भवन्ति इति यः प्रश्नः कृतः वर्तते, तस्य समाधानं च कथम् अत्र उक्तं वर्तते, नाम कः अर्थः अनयोः श्लोकयोः इति वयं पश्चात् द्रक्ष्यामः। एवं किल? आम्, तर्हि श्लोकद्वयम् आदौ पठामः। गवाक्छब्दस्य रूपाणि क्लीबे अर्चागतिभेदतः असन्ध्यवं पूर्वरूपैः 9,100 मतम्। एवं खलु, 9,100 मतं, 9,100 रूपाणि भवन्ति इति। अस्तु, विस्तरेण तु अर्थः पठिष्यते। स्वं सुप्सु नवषड् भादौ षट्के स्युस्त्रीणि जश्शसोः चत्वारि शेषे दशके रूपाणीति विभावय इति वर्तते। अस्य सामान्यतया अर्थं वयं पश्यामः। तत्र कथयति, आदौ व्याख्यायां प्रवेशादपि पूर्वं सामान्यमर्थं पश्यामः। नाम गवाक् शब्दस्य, नाम गवाच् इति कश्चन शब्दः वर्तते, तस्य शब्दस्य तद् नाम नपुंसकलिङ्गे गत्यर्थे पूजार्थे च, यतोहि अञ्चुगतिपूजनयोः इति खलु वर्तते, अर्थद्वयं तत्र वर्तते। एवम् अर्थद्वयं पुरस्कृत्य सन्धिकार्याभावम् अर्थात् प्रकृतिभावः, अमङादेशम् अपि च पूर्वरूपं च यद् वर्तते, एतेषां सन्धिकार्याणां कारणात् गोशब्दपूर्वक अञ्च धातोः एतावन्ति रूपाणि भवन्ति। मूले उक्तं खलु, गवाक् शब्दस्य रूपाणि, नाम गवाच् इति शब्दः वर्तते भोः, तत्र सन्धिवशात् ककारः दृश्यते पद्ये, वस्तुतः गवाच् इति अथवा गवाञ्च इति, तत्र नकारस्य लोपः भवति। गवाच् इति शब्दस्य रूपाणि क्लीबे अर्चागतिभेदतः, नाम नपुंसकलिङ्गे अर्चागतिभेदतः, नाम अर्चा नाम अर्चनार्थोऽपि भवति, तस्य गत्यर्थोऽपि भवति। अञ्चुगतिपूजनयोः, पूजनं नाम अर्चनम् इति,
एवम् अर्थद्वयं पुरस्कृत्य प्रकृते गवाच शब्दस्य नवरूपाणि भवन्ति, नवोत्तरशतं रूपाणि भवन्ति। अग्रे किमुक्तं तत्र असन्ध्यवं पूर्वरूपैः, तत्रापि असन्धिः नाम प्रकृतिभावः, न सन्धिः असन्धिः। अवङ् नाम अवङ् स्फोटायनस्य अवङादेशं च पुरस्कृत्य, अपि च पूर्वरूपैः, पूर्वरूपं च पुरस्कृत्य, एङि पररूपम् इत्यादि पूर्वरूपं खलु, नैव एङः पदान्तादति इत्यत्र पूर्वरूपं खलु उक्तम् इति विधित्रयम् आदाय प्रकृते नवाधिकशतं रूपं भवति इति। तच्च नाम एतेषां त्रयाणां विधीनां प्रयोगपूर्वकं कथं तानि एतावन्ति रूपाणि लभ्यन्ते तत्तु वयम् अग्रे विस्तरेण पठिष्यामः। सम्यक्। इति प्रथमस्य श्लोकस्य अभिप्रायः। इदानीं व्याख्यायां प्रविशामः। तत्र सरलतया अस्य अर्थः मया उक्तः। इदानीं व्याख्यां पश्यामः। तत्र कथयति अनिदिताम् इति अञ्चेर्गतौ नकारस्य लोपः। एवं खलु गत्यर्थकः यदा अयं धातुः प्रयुज्यते तदा तत्र अनिदितां हलोपधायाः ङिति इत्यनेन नकारस्य, यतोहि मूलतः तत्र नकारः भवति, अनच् इति भवति, तत्र परसवर्णत्वेन ञकारः श्रूयते, अनुस्वारत्वेन परसवर्णत्वेन च ञकारः श्रूयते। एवं खलु। अतः तत्र तदेव नाम नकारस्य लोपः भवति। कथयति पूजायां तु नाञ्चेः पूजायाम् इति निषेधात्, पूर्वं पठितमस्ति इदं सूत्रद्वयमपि, नाञ्चेः पूजायाम् इति निषेधात् नस्य लोपः न इत्येवं गतिपूजात्मकार्थभेदनिबन्धनलोप तदभावाभ्याम् इति यावत् इति उक्तं खलु। क्लीबे अर्चागतिभेदतः कथम् अर्चा पूजनार्थे नाम गत्यर्थे एव तत्र न लोपः भवति, केन अनिदितां हलोदायाः ङिति इत्यनेन। पूजार्थः तु यत्र वर्तते तत्र तु सः न लोपः न भवति नाञ्चेः पूजायां। सम्यक्। तदेव श्लोकस्यैव व्याख्यानं व्याख्याता क्रमशः कथयन् अस्ति। अग्रे कथयति असन्धिः इति प्रकृतिभावो विवक्षितः, तेन प्रकृतिभावः अत्र विवक्षितः वर्तते। कथयति असन्ध्यवं पूर्वरूपैः इत्यनन्तरं च शब्दः अध्याहर्तव्यः। नाम असन्ध्यवं पूर्वरूपैः च तस्य अध्याहारः कर्तव्यः। नाम एकः विषयः क्लीबे अर्चागतिभेदतः इति, द्वितीयः विषयः असन्धि अवं पूर्वरूपैः च। कथयति शतम् इत्यनन्तरम् इति शब्दश्च, नाम शतं तत्र उक्तं खलु नवाधिकशतम् इति मतं, तत्र इति शब्दस्य च अध्याहारः कर्तव्यः श्लोकस्य सरलतया अर्थावगमनाय इति भावः। सम्यक्। कथयति तथा च गत्यर्थपूजार्थभेदनिबन्धनलोपतदभावाभ्याम्। एवं खलु। गत्यर्थे लोपः भवति नकारस्य, पूजार्थे नाञ्चेः पूजायाम् इत्यनेन लोपः न भवति इति एतत् कार्यम् इति द्वाभ्यां कार्याभ्यां कथयति असन्ध्यवं पूर्वरूपैश्च, नाम प्रकृतिभावः अवङादेशः पूर्वरूपञ्च। गवाच् शब्दस्य नाम गवाच् शब्दः यः वर्तते चकारान्तः रूपाणि नवाधिकशतमिति मतं नाम सम्मतम् एवं मन्यते, अथवा एवं रीत्या अत्र उत्तरं स्वीकरोतु भवान् इत्यर्थः। सम्यक्। कथयति एतेन विंशत्याद्याः सदैकत्वे संख्यासङ्ख्येययोः इति कोशात् शतशब्दस्य संख्यात्परत्वे विंशत्याद्याः सदैकत्वे संख्यासङ्ख्येययोः इत्युच्यते। नाम तत्र विंशत्याद्याः याः सङ्ख्याः वर्तन्ते ताः सङ्ख्याः सदा एकत्वे नाम एकवचने भवन्ति इति। किञ्च सङ्ख्यार्थे सङ्ख्येयार्थे च भवन्ति।
अयं विषयः क्वचित् पूर्वं चर्चितः, नाम मूलेन चर्चितः, परन्तु मूलसम्बन्धपरतया व्याख्यायां क्वचित् चर्चितः। द्व्येकयोर्द्विवचनैकवचने इत्यत्र चर्चितो वा इति स्मरामि। अस्तु, तत्र एषा कोशपङ्क्तिः कदाचित् पठिता अथवा स्मृता वा इति चिन्तयामि। तथापि अत्र पुनरुच्यते, अस्माभिः पुनरुच्यते। कोशस्य वाक्यं वर्तते, नाम 20 याः सङ्ख्याः वर्तन्ते ताः सर्वदा एकत्वे, नाम एकवचने एव भवन्ति। सम्यक् कथयति? सङ्ख्यासङ्ख्ययोः, नाम सङ्ख्यार्थे सङ्ख्येयसङ्ख्ययोः किमुक्तं? 20 सदैकत्वे सङ्ख्याः, नाम 20 याः सङ्ख्याः वर्तन्ते ताः सर्वदापि एकवचने प्रयुज्यन्ते। अपि च सङ्ख्येयसङ्ख्ययोः, नाम सङ्ख्येयसङ्ख्यार्थे च, सङ्ख्यार्थे च इमाः सङ्ख्याः भवन्ति। सम्यक्। तर्हि तत्र यथा सङ्ख्यार्थे नाम पुरुषाणां 20, ग्रामाणां 30, सङ्ख्येयार्थे नाम एकः वृक्षः, 5 वृक्षाः, 20 वृक्षाः, एवं रीत्या तत्र उदाह्रियते। कथयति? इति कोशात् शतशब्दस्य सङ्ख्यापरत्वे, एवं खलु? नाम शतशब्दः यः वर्तते सः सङ्ख्यात्वे अपि प्रयुज्यते। सङ्ख्यापरत्वे गवाक्षब्दस्य रूपाणाम् इति भाव्यम्। गवाक्षब्दस्य रूपाणां तत्र 9,100 मतम् इति। कथयति अग्रे? सङ्ख्येयपरत्वे तु मतम् इति एकवचन अनुपपत्तिरिति निरस्तम् इति। नाम सङ्ख्येयार्थे, नाम सङ्ख्येयपरत्वे, नाम यत्र शतादिशब्दानां सङ्ख्येयार्थः प्रयुज्यते, एवं खलु? तदा तु मतम् इति एकवचन अनुपपत्तिः इति निरस्तं, नाम एकवचनम् अत्र नोपपद्यते इति निरस्तं, नाम एतादृशः आक्षेपः अत्र निरस्तः भवति इति। एवं खलु? नाम तत्र श्लोके प्रयोगविचारः एषः क्रियमाणः वर्तते। सम्यक्। नाम गवाक्षब्दस्य रूपाणि 9,100 मतम् इति कथम् अन्वयः? रूपाणि इति बहुवचने अस्ति, 9,100 इति तत्र नाम एकवचने श्रूयते इति चेत् उभयथा अपि शक्यते। कुतः? यतोहि 20 सङ्ख्याः याः वर्तन्ते ताः सङ्ख्येयार्थे अपि प्रयुज्यन्ते, सङ्ख्यार्थे अपि प्रयुज्यन्ते। यदि तु तत्र सङ्ख्यार्थः, नाम सङ्ख्यापरत्वं ग्राह्यं, नाम सङ्ख्यार्थः नाम सङ्ख्यायाः स्वस्याः एव अर्थः यत्र स्वीक्रियते, एवं खलु? यदि तत्र तादृशसङ्ख्यार्थः ग्राह्यः तर्हि तु प्रकृते प्रयोगः कथं कर्तव्यः? गवाक्षब्दस्य रूपाणां 100, यथा जनानां 20, जनानां 30 तद्वत्। यदि सङ्ख्यार्थः ग्राह्यः, यदि सङ्ख्येयार्थः ग्राह्यः तर्हि तु प्रकृते प्रयोगः सम्यक् कृतः वर्तते। नाम गवाक्षब्दस्य रूपाणि 100, मतम् इति 100 इत्यस्य विशेषणं वर्तते। अतः प्रकृते एकवचनं न सम्भवति इति यैः आक्षिप्यते तन्न युज्यते। अत्र पुनः कश्चन विचारः वर्तते, गतविचारं स्मरन्तः अग्रिमविचारमपि अत्र करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तनपुंसकलिङ्गप्रकरणस्यास्य अस्माकं क्रमे 7मः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।